अथाष्टमः सर्गः। मन्थरा त्वभ्यसूयैनामुत्सृज्याभरणम् हि तत् उवाचेदन्ततो वाक्यम् कोपदुःखसमन्विता हर्षम् किमर्थमस्थाने कृतवत्यसि बालिशे शोकसागरमध्यस्थम् नात्मानमवबुध्यसे मनसा प्रसहामि त्वाम् देवि दुःखार्दिता सती यच्छोचितव्ये हृष्टासि प्राप्य त्वम् व्यसनम् महत् शोचामि दुर्मति त्वम् ते काहि प्राज्ञा प्रहर्षयेत् अरेः सपत्नी पुत्रस्य वृद्धिम् मृत्योरिवागता भरतादेव रामस्य राज्ञसाधारणाद्भयम् तद्विचिन्त्य विषण्णास्मि भयम् भीताद्धिजायते लक्ष्मणो हि महाबाहू रामम् सर्वात्मना गतः शत्रुघ्नश्चापि भरतम् काकुत्स्थम् लक्ष्मणो यथा प्रत्यासन्नक्रमेणापि भरतस्यैव भामिनी राज्यक्रमो विसृष्टस्तु तयोस्तावद्यवीयसोः विदुषः क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ती तवात्मजम् सुभगा किल कौसल्या यस्याः पुत्रोऽभिषेक्ष्यते यौवराज्येन महता श्वः पुष्येण द्विजोत्तमैः प्राप्ताम् वसुमतीम् प्रीतिम् प्रतीताम् हतविद्विषम् उपस्थास्यसि कौसल्याम् दासीव त्वम् कृताञ्जलिः एवम् च त्वम् सहास्माभिस्तस्याः प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेष्य त्वम् हि गमिष्यति हृष्टाः खलु भविष्यन्ति रामस्य परमास्त्रियः अप्रहृष्टा भविष्यन्ति स्नुषास्ते भरतक्षये ताम् दृष्ट्वा परमप्रीताम् ब्रुवन्तीम् मन्थराम् ततः रामस्यैव गुणान् देवी कैकेयी प्रशशंसः धर्मज्ञो गुणवान् दान्तः कृतज्ञः सत्यवान् शुचिः रामो राजसुतो ज्येष्ठो यौवराज्यमतोऽर्हति भ्रातॄन् भृत्यांश्च दीर्घायुः पितृवत्पालयिष्यति सन्तप्यसे कथम् कुब्जे श्रुत्वा रामाभिषेचनम् भरतश्चापि रामस्य ध्रुवम् वर्षशतात् परम् पितृपैतामहम् राज्यमवाप्स्यति नरर्षभः सा त्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमिदम् परितप्यसे यथा वै भरतो मान्यस्तथा भूयोऽपि राघवः कौसल्यातोऽतिरिक्तम् च मम शुश्रूषते बहु राज्यम् यदि हि रामस्य भरतस्यापि तत्तदा मन्यते हि यथात्मानम् यथा भ्रातॄंस्तु राघवः कैकेय्या वचनम् श्रुत्वा मन्थरा भृशदुःखिता दीर्घमुष्णम् विनिश्वस्य कैकेयीमिदमब्रवीत् अनर्थदर्शिनी मौर्ख्यान्नात्मानमवबुध्यसे शोकव्यसनविस्तीर्णे मज्जन्ती दुःखसागरे भविता राघवो राजा राघवस्य च यः सुतः राजवंशात्तु भरतः कैकेयी परिहास्यते न हि राज्ञः सुताः सर्वे राज्ये तिष्ठन्ति भामिनी स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत् तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवाः स्थापयन्त्यनवद्याङ्गि गुणवत्स्वितरेष्वपि असावत्यन्तनिर्भग्नस्तव पुत्रो भविष्यति अनाथवत्सुखेभ्यश्च राजवंशाच्च वत्सले साहम् त्वदर्थे सम्प्राप्ता त्वम् तु माम् नावबुध्यसे सपत्निवृद्धौ यामे त्वम् प्रदेयम् दातुमर्हसि ध्रुवम् तु भरतम् रामः प्राप्य राज्यमकण्टकम् देशान्तरम् नाययिता लोकान्तरमथापि वा बाल एव तु मातुल्यम् भरतो नायुतस्त्वया सन्निकर्षाच्च सौहार्दम् जायते स्थावरेष्विव भरतानुवशात् सोऽपि शत्रुघ्नस्तत्समम् गतः लक्ष्मणो हि यथा रामम् तथायम् भरतम् गतः श्रूयते हि द्रुमः कश्चिच्छेत्तव्यो वनजीवनैः सन्निकर्षादिशीकाभिर्मोचितः परमाद्भयात् गोप्ता हि रामम् सौमित्रिर्लक्ष्मणम् चापि राघवः
अश्विनोरिव सौभ्रात्रम् तयोर्लोकेषु विश्रुतम् तस्मान्न लक्ष्मणे रामः पापम् किञ्चित् करिष्यति रामस्तु भरते पापम् कुर्यादेव न संशयः तस्माद्राजगृहादेव वनम् गच्छतु राघवः एतद्धि रोचते मह्यम् भृशम् चापि हितम् तव एवम् ते ज्ञातिपक्षस्य श्रेयश्चैव भविष्यति यदि चेद्भरतो धर्मात् पित्र्यम् राज्यमवाप्स्यति स ते सुखोचितो बालो रामस्य सहजो रिपुः समृद्धार्थस्य नष्टार्थो जीविष्यति कथम् वशे अभिद्रुतमिवारण्ये सिंहेन गजयूथपम् प्रच्छाद्यमानम् रामेण भरतम् त्रातुमर्हसि दर्पान्निराकृता पूर्वम् त्वया सौभाग्यवत्तया राममाता सपत्नी ते कथम् वैरम् न यापयेत् यदा च रामः पृथिवीमवाप्स्यते प्रभूतरत्नाकरशैलसंयुता तदा गमिष्यस्य शुभम् पराभवम् सहैव दीना भरतेन भामिनी यदा हि रामः पृथिवीमवाप्स्यते ध्रुवम् प्रणष्टो भरतो भविष्यति अतो हि सञ्चिन्तय राज्यमात्मजे परस्य चैवास्य विवासकारणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 8मः सर्गः।